नमो नमः. सर्वेभ्यो मान्यवरेभ्यो नमः. सर्वेभ्यो संस्कृत अनुरागेभ्यो जनेभ्यो श्रोतृवर्गाय च नमो नमः. अद्य श्रावण पौर्णिमा संस्कृत दिनः. संस्कृत दिनस्य शुभपर्वणि सर्वेषां कृते भूर्यः शुभकामनाः. अस्मिन् अवसरे अहं डॉक्टर विनीता केतन देशपांडे भवतां सर्वेषां स्वागतं करोमि. पुरा श्रावण पौर्णिमायां दिने गुरुगृहे शिष्याणां वेदपठनादि इत्यस्य प्रारम्भं भवति स्म. तदारभ्य पौषपौर्णिमापर्यन्तं ते सर्वे सम्यक् अध्ययनं कुर्वन्ति स्म. अतः सम्प्रति अपि संस्कृतदिनः सोत्साहं सम्पद्यते. भाष्यते इति भाषा. भाष्यते इति भाषा. सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया. सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया. अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना. अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना. अद्य अस्माकं सुगम संस्कृतं रिसर्च एंड करियर डेवलपमेंट सेंटर नाशिक भवतां सर्वेषां कृते अनेकान् मनोरञ्जकान् कार्यक्रमान् सादरीकरिष्यति. सर्वे तस्य आनन्दम् अनुभवन्ति इति आशा. संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणम्. संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणम्. संस्कृतस्य सेवनम्. कार्यगौरवं स्मरन् विघ्नवारिधिं तरन्. कार्यगौरवं स्मरन् विघ्नवारिधिं तरन्. लक्ष्यसिद्धिमक्षिसा करोमि सोद्यमस्वयं. यावदेति संस्कृतं प्रतिजनं गृहं गृहं तावदविरता गतिस्तावदनुपदं पदं. तावदविरता गतिस्तावदनुपदं पदं. संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणम्. संस्कृतस्य सेवनम्. कामयेन सम्पदं भोगसाधनं सुखं. कामयेन सम्पदं भोगसाधनं सुखं. किञ्चिदन्यदाद्रिये विना न संस्कृतोन्नतिं. गौरवास्पदं पदं नेतुमद्य संस्कृतं. बद्धकटिरयं जनो निधाय जीवनं पणं. बद्धकटिरयं जनो निधाय जीवनं पणं. संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणम्. संस्कृतस्य सेवनम्. भाषिता च वागियं भाषिता भवेत् ध्रुवं. भाषिता च वागियं भाषिता भवेत् ध्रुवं. भाष्यमाणतां समेत्य राजतां पुनश्चिरं. भरतभूमिभूषणं सर्ववाग्विभूषणं संस्कृतिप्रवाहकं संस्कृतं
विराजतां संस्कृतिप्रवाहकं संस्कृतं विराजतां संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं संस्कृतस्य सेवनम्। कार्यक्रमस्य प्रमुखः अतिथिः रूपेण विराजमानः अस्ति डॉक्टर अनिरुद्ध मण्डलिक महोदयः। स्वागतं महोदय। कार्यक्रमस्य शुभारम्भः दीपप्रज्वलनेन कुर्मः। अतः अहम् अध्यक्षमहोदयं तथा गौरीमहोदयां प्रार्थये यत् दीपप्रज्वलनं कृत्वा अज्ञानरूपी अन्धकारस्य नाशं करोतु। अग्निज्योति अग्निज्योति रविज्योति रविज्योति चन्द्रज्योति तथैव च चन्द्रज्योति तथैव च उत्तमः सर्वज्योतीनाम् उत्तमः सर्वज्योतीनां दीपोऽयं दीपोऽयं प्रतिगृह्यताम् प्रतिगृह्यताम्। अहम् अत्र गौरी महोदयां प्रार्थयत् अस्मान् चतुर्वाक्यानि उपदेशयतु। नमो नमः सर्वेभ्यो ज्येष्ठेभ्यो गुरुवर्येभ्यो संस्कृत अध्यापकेभ्यो संस्कृत रसिकेभ्योश्च मे सादरं प्रणामाः। संस्कृत दिनस्य सर्वेषां कृते हार्दाः शुभेच्छाः। मम नाम गौरी सुनील जोशी। अहं सुगम संस्कृतं रिसर्च एंड करियर डेवलपमेंट सेंटर नासिक इत्यस्याः संस्थायाः संस्थापिका संचालिका च। सर्वप्रथमं येषां संकल्पनया प्रेरणया च एतस्याः संस्थायाः वटवृक्षः जातः अस्ति, परम् अद्य ते केवलम् अस्मत्सु प्रेरणास्वरूपेण उपस्थिताः सन्ति, तेषां कै सुनील जोशी महोदयानां पवित्र स्मृतये मम विनम्रम् अभिवादनम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। महोदय, भवता दर्शिते पथि चलन्ती अहं भवतां शुभेच्छां कामये। अद्य संस्कृतदिनः। का अस्ति एषा संस्कृतभाषा? केचन जनाः वदन्ति संस्कृतं भारतस्य प्राचीनतमासु भाषासु एकतमा भाषा अस्ति। केचन वदन्ति एषा तु देवानां भाषा, देवभाषा वा एषा मृता भाषा, अधुना न कोऽपि वदति। परम् एषा न केवलं देवभाषा न वा मृतभाषा, एषा तु जनभाषा अस्ति। अतीव मधुरं सुलभं च संस्कृतम् अस्ति। सुरस सुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना इति महतिः अस्ति संस्कृत भाषायाः। तर्हि जनाः संस्कृतस्य अध्ययनं किमर्थं न कुर्वन्ति इति चिन्तयित्वा जनानां कृते सरलतया सुगमतया संस्कृतस्य अध्ययनम् अध्यापनं च भवेत् इति उद्देशं मनसि निधाय सुगम संस्कृतस्य स्थापना गत 28 वर्षेभ्यः प्राक् जाता। संस्कृतं विना नैव संस्कृतिः इति अस्ति अस्माकं विचारः। संस्कृतभाषा न केवलम् एका भाषा, परं संस्कृतभाषा एका विचारधारा अस्ति, एकः विचारप्रवाहः अस्ति, एकं मन्थनं च अस्ति। सर्वाणि शास्त्राणि
संस्कृतभाषायां विकसितानि सन्ति। शस्त्रं तथा च शास्त्रम् इत्यस्य तन्त्रमपि संस्कृतभाषायां विकसितमस्ति। मन्त्रं भवेत् वा तन्त्रं भवेत्, शस्त्रं भवेत् वा शास्त्रं भवेत्, सर्वं संस्कृतभाषायाम् एव अस्ति। विज्ञानस्य नैके शोधाः संस्कृतभाषायाम् एव सन्ति। तर्हि एषा गङ्गाधारा, एषा संस्कृतस्य गङ्गाधारा पुनरपि वहताम् इति विचारेण संस्कृतस्य अध्ययनम् अध्यापनं च सुलभं भवेत् इति कारणेन वयं संस्कृतपाठनम् आरब्धं कृतवन्तः। सुगम संस्कृतम् इति संस्थायां प्रतिवर्षं 500 अधिकाः छात्राः प्रविशन्ति, संस्कृतस्य अध्ययनं च कुर्वन्ति। अत्र 5मी कक्षातः 12शी कक्षापर्यन्तम् SSC, CBSE तथा च ICSE बोर्डतः छात्राः सन्ति। टिळक महाराष्ट्र विद्यापीठस्य BA तथा च MA इत्यादयः अभ्यासक्रमाः अपि अत्र पाठ्यन्ते। तेषाम् उपजीविकायाः साधनम् अपि संस्कृतम् एव भवेत् इति अस्ति अस्माकं प्रयत्नः। तेषु केचन अधुना संस्कृते एव उपार्जनम् अपि कुर्वन्ति इति अस्माकं बहु आनन्दस्य विषयः अस्ति। प्रतिवर्षं सुगम संस्कृतं मध्ये नासिकतः सर्वासु शालासु छात्राः प्रविष्टाः सन्ति। शालान्त परीक्षायाम् अपि एते छात्राः 100% गुणान् प्राप्नुवन्ति। अस्मिन् वर्षे अपि 12शी कक्षायाः तेजस्वी राणे 100 गुणान् प्राप्य राज्यस्तरे सर्वप्रथमा आगता अस्ति। तथा च शालान्त परीक्षायाम् इत्युक्ते 10मी कक्षायाम् अस्माकं 10 छात्राः 100 गुणान् प्राप्य संस्कृते राज्यस्तरे सर्वप्रथमाः आगताः सन्ति। तथैव अस्माकं विद्यार्थिनी कुमारी शाम्भवी पारखी, एषा अपि टिळक महाराष्ट्र विद्यापीठद्वारा आयोजितासु परीक्षासु सर्वप्रथमा आगता अस्ति राज्यस्तरे। एषः बहु आनन्दस्य विषयः अस्माकं कृते तथा च पालकानां कृते अपि। अधुना एतत् सर्वं मनसि विधाय नूतनाः अभ्यासक्रमाः अपि अस्माभिः आरब्धाः सन्ति। यथा ऑनलाइन स्पोकन संस्कृत, सद्यस्क संभाषण वर्गाः, ऑनलाइन संस्कृत पठन वर्गाः, ऑनलाइन स्तोत्र पठन वर्गाः, ऑनलाइन संस्कृत साहित्यस्य अध्ययनं च एतादृशाः नूतनाः अभ्यासक्रमाः अपि अस्माभिः आरब्धाः। एतेषु अभ्यासक्रमेषु विविधेषु स्तरेषु विविधेषु देशेषु च छात्राः प्रविष्टाः सन्ति। यथा UK तः, बैंकॉक तः, US तः तथा च भारतदेशे अपि विविधेषु राज्येषु यथा आसाम, ओरिसा, गुजरात, राजस्थान, देहली इत्यादिषु स्थानेषु अपि छात्राः अत्र सन्ति। एते सर्वे ऑनलाइन संस्कृत संभाषणेन बहु प्रमुदिताः सन्ति, संभाषणशीलाः च सन्ति। एतेषां वयोगटः अपि भिन्नः। यथा 4 वर्षेभ्यः आरभ्य 78 वर्षापर्यन्तं जनाः अस्मिन् वर्गे सन्ति। एतादृशः जनप्रवाहः अस्यां धारायाम् अधुना प्रविष्टः अस्ति। निश्चितम् अधुना संस्कृतं सर्वेषु स्तरेषु प्रसारितः अस्ति। ग्रामे नगरे समस्त राष्ट्रे अधुना संस्कृत भवनानि रचितानि सन्ति। एवमेव संस्कृतिः एव भारतस्य मूलाधारः अस्ति। तथा च संस्कृतेः आधारः संस्कृतम् इत्येव भारतीय परम्पराणां मूलाधारः। अतः जयतु संस्कृतं, जयतु भारतम्। प्रतिवर्षं भिन्नः उपक्रमः अपि संस्थाद्वारा आयोज्यन्ते। यथा कालिदासदिनः, संस्कृतदिनः,
गीतामहोत्सवः च संस्कृतायनम् इति एतस्य एव उपक्रमस्य एकः भागः अस्ति। सद्यस्कप्रणाली आयोजिताः एषः कार्यक्रमः प्रथमवारम् एव सम्पद्यते। अत्र एते मम सर्वछात्राः यथा डॉक्टर विनीता देशपांडे, गोवातः आदिश्री कोरडे, मृगेशा पत्की, श्रुति जाधव, श्रद्धा कुलकर्णी, मीनाक्षी, अंकिता भगिनी एतादृशाः छात्राः बहु सहकार्यं कृतवन्तः। तेषाम् एव एते सर्वे प्रयत्नाः अत्र दृश्यन्ते। तथा च उर्वी, मानसः च अपि अत्र बहु साहाय्यं कृतवन्तौ। एतेषां सर्वेषां परिश्रमाणाम् एव एतत् फलम् अस्ति संस्कृतायनम्। धन्यवादाः। अहो भाग्यं यत् डॉक्टर अनिरुद्ध मंडलिक महोदयस्य रूपेण महान् अतिथिः अद्य अस्मान् उपदेशयति। अतः सुषमा भगिनीम् अहं प्रार्थये यत् अतिथिपरिचयं करोतु। धन्यवादः। नमो नमः। अहं सुषमा संजीव गोरवाडकर। एतत् मम अहोभाग्यं यत् प्रमुख अतिथि प्राध्यापक डॉक्टर अनिरुद्ध मंडलिक महोदयानि परिचयस्य अवसरः मया लब्धः। संस्कृतस्य सेवनं संस्कृताय जीवनम् इति पङ्क्ति डॉक्टर अनिरुद्ध महोदयेन यथार्थकृतामस्ति। मान्य डॉक्टर मंडलिक महोदयैः संस्कृत विभाग प्रमुखः इति पदम् अलङ्कृतम् अस्ति। अत्र भवान् प्रसिद्धः लेखकः अपि। रघुवंशं शब्दकोशः, घटकर्पर काव्यं, संस्कृत व्याकरण दीपिका, भोजाची रामकथा एतानि भवतां प्रसिद्धानि पुस्तकानि सन्ति। नैकाभिः संस्थाभिः अत्र भवान् पुरस्कृतः। यथा विशेष अभ्यासक पुरस्कार राज्यस्तरीय, संस्कृत प्रचार प्रसारार्थं विशेष योगदानस्य पुरस्कारः, उत्कृष्ट अध्यापकः इति महाविद्यालयिनः पुरस्कारः, नागहरि पुरन्दरे पुरस्कारः, शिवदास पुनमचन्द् चाण्डक पुरस्कारः। तथैव अत्र भवतः नैकानि राष्ट्रीय अन्ताराष्ट्रीय च शोधनिबन्धानि अपि प्रसिद्धानि। संस्कृतदिनस्य कार्यक्रमस्य कृते प्रमुखातिथिपदम् अत्र भवान् अलङ्क्रियते इति पदस्यैव इति यथोचितः सन्मानः इति अहं मन्ये। अतिथिः देवो भव, अतिथिः देवो भव इति अस्माकं परम्परा। अतः अहं गौरी महोदयां प्रार्थये यत् कृपया प्रमुख अतिथीनां सत्कारं करोतु। सर्वेभ्यो नमो नमः। आज संस्कृत दिन। या संस्कृत दिनाचं महत्त्व आपण सर्वजण जाणतो। श्रावणी पौर्णिमेला हा संस्कृत दिन जो आहे तो साजरा केला जातो। प्राचीन काळी शिक्षण पद्धतीचा आपण जर विचार केला तर असं आपल्या लक्षात येतं की या दिवशी शिक्षण सत्राला सुरुवात केली जायची। वेदाध्ययन, वेदपठन, अध्यापन हे संपूर्ण या दिवशी सुरुवात व्हायचं। खऱ्या अर्थानं शिक्षणाला या दिवशी सुरुवात होत असते आणि म्हणून ही प्राचीन परंपरा जी आहे त्या प्राचीन परंपरेचा आधार घेऊन ही श्रावणी पौर्णिमा संस्कृत दिन म्हणून इथे साजरी होत असते। आता संस्कृतचं महत्त्व आणि संस्कृत दिन हा साजरा का करायचा आपल्या एक लक्षात येईल। पहा की ही भाषा अति प्राचीन भाषा आहे हे आपण जाणतो। या भाषेला इतकं महत्त्व काय आहे तर ही अमरवाणी, गिरवाण भारती, सुरवाणी म्हणून संबोधली जाते।
ही भाषा सर्व भाषांची जननी आहे असंही संबोधलं जातं. इतकं अगाध ज्ञान या संपूर्ण संस्कृत भाषेच्या वाङ्मयामध्ये, साहित्यामध्ये सामावलेलं आहे. म्हणून आपण या विचारांना सुरुवात करण्यापूर्वी या शांत अशा तेजाला प्रथम प्रार्थना करूया. दिक्कालादनवच्छिन्नानंत चिन्मात्र मूर्तये स्वानुभुत्तेक मानाय नमः शांताय तेजसे. सुंदर अशी सुभाषितांची रचना करणारे विविध असे सुभाषितकार, त्यातून आपल्याला मिळणारे विविध विचार आपली शारीरिक, मानसिक, बौद्धिक, वाचिक या संपूर्ण गोष्टींची शुद्धता करण्याचं सामर्थ्य या संस्कृत भाषेमध्ये असणाऱ्या विचारांमध्ये आहे. आणि म्हणून आपण हे अध्ययन केलं पाहिजे. आता हा संस्कृत दिनाचा हा कार्यक्रम किंवा हा संस्कृत दिन हा केव्हा सुरू झाला? साधारण 1969 साली ही श्रावणी पौर्णिमा म्हणजे संस्कृत दिन म्हणून साजरी करायचा मानस जो आहे, साजरी करायचं निश्चित जे आहे, तर ते या ठिकाणी भारत सरकारने केलं आणि तेव्हापासून आपण ही साजरी करतो आहोत. हा दिन जो आहे तो साजरा करतो आहोत. ही संस्कृत भाषेची एक आपल्याला गौरव इथे व्हावा हा उद्देश या दिनाचा निश्चितच आहे. तसे आपण कालिदास दिन, गुरुपौर्णिमा वगैरे अनेक कार्यक्रम इथे साजरे करत असतो. हे महोत्सव आपण नेहमी करत असतो. परंतु संस्कृत दिनाचं महत्व म्हणजे या संस्कृत भाषेच्या विविधांगी असणारं जे काही वैभव आहे त्या वैभवाचा गौरव या ठिकाणी करायलाच पाहिजे. मग अनेक विषय आहेत. एक भाषा म्हणून बघा किंवा यात आलेल्या या साहित्याला शास्त्र म्हणून बघा, एक विज्ञान म्हणून बघा. कारण इतकं सामर्थ्य यामध्ये आहे की आपण कोणत्याही विषयाला स्पर्श करा, त्याचं ज्ञान या भाषेच्या वाङ्मयामध्ये, या भाषेमध्ये आपल्याला निश्चितपणे सापडतं. आणि म्हणून विविध प्रकारे विचार करता जिथे संस्कार, परिपूर्ण संस्कार मिळेल अशीच ही भाषा आहे असं मी निश्चितपणे म्हणेन. कारण संस्कृत हा शब्द संस्कारित केलेले अशा अर्थानच येतो. कारण सम अधिक कृ असा संस्कृत हा धातू जो आहे तर तो आपल्याला या ठिकाणी दिसेल. संस्करण केलं गेलं आणि त्या भाषेला संस्कृत म्हटलं गेलं. कारण भाषेला वैदिक भाषा, प्राचीन भाषा आणि नंतर अर्वाचीन भाषा, जी भाषा संस्कृत म्हणून संबोधली गेली, त्यात व्याकरणशास्त्रकारांचा खूप मोठं योगदान या ठिकाणी आहे. महर्षी पाणिनींचं योगदान तर खूप मोठं आहे. कारण या भाषेमध्ये असणारं जे शास्त्र आहे ते शास्त्र इथे सूत्र पद्धतीनं बांधून आपल्याला मानसिक असो किंवा वाचिक असो, अर्थातच सर्वात जास्त आपण बघितलं भाषिक, अर्थात भाषा आणि आपली वाणी हिचं शुद्धीकरण जे आहे तर या शास्त्रातून या ठिकाणी होतं. म्हणून पहिलं जर आपण बघितलं तर महत्व जे आहे तर हे व्याकरणशास्त्राला किंवा जे शिक्षा ग्रंथ आहेत त्या ग्रंथांना या ठिकाणी दिलं पाहिजे, जे भाषाशास्त्रीय, भाषा वैज्ञानिक पद्धतीने अभ्यास या ठिकाणी करतात. आणि म्हणून आजचा दिवस या भाषेचा गौरव करण्याच्या दृष्टीनं हा महत्वपूर्ण असा या ठिकाणी ठरतो. ही भाषा काय करते? अर्थातच ती संस्कारक्षम आहे. ती संस्कार करते आणि आपल्याला संस्कृतीचं दर्शन सुद्धा घडवते. आणि म्हणून जसा
मी नेहमी या ठिकाणी सांगतो की सम अधिक क्लू हा धातू या तीनही शब्दांमध्ये आपल्याला पाहायला मिळेल. संस्कृत, संस्कार आणि संस्कृती. शेवटी हे निश्चितपणे आपल्याला वाक्य माहिती आहे. नेहमी जर आपण ऐकतो संस्कृती ही संस्कृताश्रिता, म्हणून संपूर्ण वाङ्मय जर आपण बघितलं तर आपल्याला निश्चितपणे कळेल की इथे हे भाषेमध्ये आलेलं प्रत्येक शास्त्र, प्रत्येक साहित्य हे आपल्याला संस्कारच त्या ठिकाणी देतं. मग आता उल्लेख केल्याप्रमाणे शारीरिक असो, मानसिक असो, बौद्धिक असो, या विविध पातळींवर, वाचिक असो, या विविध पातळींवरती या भाषेचा संस्कार जो आहे तर तो आपल्याला या ठिकाणी पाहायला मिळेल. ध्वनिशास्त्र आपल्याला काय सांगतं, उच्चारशास्त्र आपल्याला काय सांगतं, वैद्यकशास्त्र आहे, वनस्पतीशास्त्र आहे, यामध्ये आपल्याला वृक्षविज्ञान हा ग्रंथ जो आहे तो सगळ्यांना माहिती आहे. वृक्षविज्ञानाचा या ठिकाणी असेल, ऋषी पाराशरांचा आहे, खगोलशास्त्राचा अध्ययन बघा, स्थापत्यशास्त्र असो, हे विविध जे काही ग्रंथ आहेत या ग्रंथांचं अध्ययन या भाषेनं आपल्याला या ठिकाणी दिलेलं आहे. जाता जाता फक्त एका शुक्ल यजुर्वेदातील एका संदर्भाचा उल्लेख या ठिकाणी करूया आणि आपण थांबूया की परमेश्वराला आपण प्रार्थना करूया की शक्ती, तेज रूप, सामर्थ्य रूप, बल रूप, ओजस स्वरूप, उत्साह स्वरूप हे संपूर्ण जे काही आहे ते माझ्या ठिकाणी येऊ दे, जेणेकरून मी या संस्कृत भाषेसाठी माझं जीवन जे आहे तर ते समर्पित करू शकेन आणि हेच माझं ध्येय असेल. जी सेवा मला करता येईल, संपूर्ण आयुष्य माझं जर या भाषेसाठी, या देववाणीसाठी जर समर्पित केलं तर ते जणू काही त्या खारीनं केलेल्या, रामाला सहकार्य केलेल्या या खारीच्या वाट्याप्रमाणे असणार आहे. त्यामुळे कितीही जन्म द्या, ही सेवा पूर्ण होणार नाही आहे. आणि म्हणून तेजोसी तेजो महिधेहि, वीर्यमसि वीर्यं महिधेहि, बलमसि बलं बलं महिधेहि, ओजोस्योजो महिधेहि, मन्युरसि मन्युं महिधेहि, सहोसी सहो महिधेहि. हे संपूर्ण जे काही आहे हे परमेश्वरा माझ्यामध्ये ठेव, जेणेकरून मी या ठिकाणी एक वेगळ्या प्रकारे काहीतरी साध्य करू शकेन. आणि म्हणून संगच्छत्वं संवदत्वं संवो मनांसि जानताम्, देवा भागं यथा पूर्वे संजानाना उपासते. असं म्हणून आपण या ठिकाणी थांबूया. आपण सर्वांना मी इथे शुभेच्छा देतो आणि या संस्कृत दिनाच्या पुन्हा एकदा शुभेच्छा आपण सर्वांना. धन्यवादः. संस्कृत भाषा यथा ज्ञानवर्धनाय तथा मनोरञ्जनाय अपि अस्ति. ज्ञानविनोदयोः अद्भुत संगमं दृश्यते अत्र. अस्मत्सदृशाणां संस्कृतप्रेमिणां कृते तु एषः संस्कृतदिनः महोत्सवः एव अस्ति. यद्यपि कोरोना सर्वत्र भयं निर्मातुं प्रबलः, तथापि संस्कृतजनानां कृते न कोऽपि प्रतिबन्धः. ते सर्वत्र नूतनं मार्गम् अवलम्ब्यते. कोऽपि सन्देहः वा? बाल्यकाले वयं सर्वे मातुलग्रामस्य गच्छति स्म, स्मर्यते किल? अधुना अस्मिन् वर्षे तु एते बालकाः मातुलग्रामस्य गन्तुं न शक्तवन्तः. अतः ते अस्माकं मातुलग्रामस्य वर्णनम् एकेन गीतेन कुर्वन्ति. गीतम् अस्ति झुकु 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 अग्निशकटिका. झुकु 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 अग्निशकटिका, धूम्रशलाका गगने लिखिता, धावन् वृक्षः पश्याम, मातुलग्रामं गच्छाम गच्छाम, मातुलग्रामं गच्छाम.
झुकु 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 अग्निशकटिका धूम्रशलाका गगने लिखिता धावन् वृक्षाः पश्याम मातुलग्रामं गच्छाम गच्छाम मातुलग्रामं गच्छाम मातुलग्रामः अतीव विशालः रजतसुवर्णा नाटुकदेशः मातुलग्रामः अतीव विशालः रजतसुवर्णा नाटुकदेशः रम्यां शोभां पश्याम मातुलग्रामं गच्छाम गच्छाम मातुलग्रामं गच्छाम मातुलपत्नी बहुगौरी मातुलपत्नी बहुगौरी वदिष्यति कुत्रतः शिशुसेना भागिनेया नाम्नानि कथयाम मातुलग्रामं गच्छाम गच्छाम मातुलग्रामं गच्छाम मातुलानि पाके निपुण मम सततं मधुरं मिष्टान्नं मातुलानि पाके निपुण मम सततं मधुरं मिष्टान्नं स्वादु अपूपं खादाम मातुलग्रामं गच्छाम गच्छाम मातुलग्रामं गच्छाम ओहो सर्वेषां मनोयात्रां जाता वा अधुना आगतानु सर्वे मातुलग्रामात् गृहं बुभुक्षिताः खलु चिन्तां नास्ति अत्र दुर्गेशस्य उपहारगृहम् अस्ति एतेन रीतेन शृणुमः मेनुपत्रिका गायक व्रजेश मनोहर सप्तमी मनसि दिवा भुंजे भुंजे हेये सा माता मम दिवारात्रं ब्रूते नैव सदैव खादत्वं भोजनालये खे ननु कथमपि सौर्यङ्को रमते तथैव चित्तं रमते बहिस्थे भोजने मे खलु आलुवटकं रोचते रसगुल्लकः खलु रोचते मधु खादत् न तज्जीव हेतु खलु पुषो या हैना क्वायत भुक्त्वा फलरसं तु पिबत्वा खादमूलफलं त्वं शीघ्रं दृष्टाशकटीसा बहुखाद्यानि पदार्थदृष्टा श्रीखण्डपूरिका गृहीता कुण्डलिका अपि बहु च भुक्ता दृष्टाशकटीसा कुरुकुरी अपि मया भुक्ता जलपूरिका अपि मया भुक्ता वटकरोटी अपि क्वारलुप्ता न जाने किं च मे खादनीयं नैव कस्मै हि देयं सकलमपि चाशनीयं खादनीय भोजनीयं न जाने किं च मे खादनीयं नैव कस्मै हि देयं सकलमपि चाशनीयं पशरे पशे अलकुं पशरे मधु अलकुं पशरे श्याम अलकुं पशरे तनुमुल्क खादामा अधुना रे किं किं पिबामा अधुना रे किं किं I need
अनीत अनीत लड्डुक अनीत पीयूषध्वान सतीत पीत अनीत सर्वम् अनीत गव्यम् एतानि च खाद्यानि तेजानि अनीत अनीतो लड्डुक अनीत पीयूषधून सपीत पीत अनीत सर्वम् अनीत गव्यम् एतानि च खाद्यानि तेजानि दृष्टाशकटी साभौ खाद्यानि पदार्थ दृष्ट्वा जलपूरिकापि मांसि भुक्ता वट्टकरोटी अपि कारयुक्ता दृष्टाशकटी साभौ एतद् गीतं श्रुत्वा अहं तु अतीव बुभुक्षिता। कार्यक्रमानन्तरम् अहं व्रजेशस्य भोजनालयं गमिष्यामि, रुचिराणि खाद्यपदार्थानि खादिष्यामि च। नाटिका पुत्रसङ्गमः। ज्ञानशाकुन्तलम् इति महाकवेः कालिदासस्य श्रेष्ठतमं नाटकम् अस्ति। काव्येषु नाटकं रम्यं तत्र रम्यशकुन्तला इति तस्य ख्यातिः अस्ति। अधुना सुगमसंस्कृतस्य सम्भाषणवर्गस्य वसईनगरस्य छात्राः सादरीकरिष्यन्ति अभिज्ञानशाकुन्तलं सप्तमः अङ्कः पुत्रसङ्गमः। ऋषिमारीचस्य आश्रमे राजा दुष्यन्तः एकं तेजस्विनं पुत्रं पश्यति। स बालकः सिंहेन सह क्रीडन् अस्ति। तं दृष्ट्वा दुष्यन्तस्य मनसि पुत्रवात्सल्यं जनयति। अङ्कस्य अन्ते राजा दुष्यन्तः जानाति यत् एषः सर्वदमनः एव तस्य पुत्रः अस्ति। एवं पुत्रसङ्गमः भवति। अधुना पश्यामः लघुनाटिकां पुत्रसङ्गमः। मा खलु चापलं कुरु, कथं गत एवात्मनः प्रकृतिम्। अभूमिः अमाविनयस्य कोनु खलु एष निषिध्यते। अये कोनु खलु अयम् अनुबन्ध्यामान तपस्विनाभ्याम् अबालसत्त्वबालः। जृम्भस्व सिंह दन्तास्ते गणयिष्यामि। अविदितः किं नोपत्य निर्विशेषाणि सत्त्वानि विप्रकरोषि हन्त वर्धते तव संरम्भः। स्थाने खलु ऋषिजनेन सर्वदमन इति कृतनामधेयोऽसि। किं नु खलु बालेऽस्मिन् नवरस इव पुत्रे स्निहति मे मनः। न्यूनम् अनुपत्यतां मां वत्सलयति। वत्स मुज्जेन बालमृगेन्द्रम् अपरं क्रीडनकं ते दास्यामि। कुत्र देहि तत्। कथं चक्रवर्ती लक्षणम् अपि अनेन धार्यते। न शक्यतो वाचा मात्रेण एष विरमयितुं गच्छत्वं मदीयुटजे मार्कण्डेयस्य ऋषिकुमारस्य वर्णचित्रितो मृत्तिकामयर तिष्ठति तमसो उपहर। तथा भद्रयहि तावत् मोचयानेन दुर्मोहहस्तग्रहेण बाध्यमानं बालमृगेन्द्रम्। अयि भो महर्षिपुत्र। भद्रमुख न खल्वयं ऋषिकुमारः। न चेत् मुनिकुमार अयम्। अत्र कोऽस्य व्यपदेशः। पुरुवंशः। कथ एकान्वयो मम। यदि तावदस्य शिशुर्मातरं नामतः पृच्छामि अथवा अनार्यः परदारव्यवहारः। सर्वदमन शकुन्तलावण्यं प्रेक्षस्व। कुत्र वा मे माता। नाम सदृशेन वञ्चितो मातृवत्सलः। किं वा शकुन्तला इत्यस्य मातुराख्या। अहो रक्षाकरणकमस्य मणिमध्ये न दृश्यते। अलमावेगेन ननु इदम् अस्य सिंहशावक विमर्दात परिभ्रष्टम्। मा खलु इदम् अवलभ्य कथं गृहीतमनेन। किमर्थ प्रतिश्रद्धा स्मः।
एषा अपराजिता नाम औषधिः अस्य जातकर्मसमये भगवता मारीचेन दत्ता एताकुलं मातापितरौ आत्मनं च वर्जयित्वा अपरो भूमिपतिता न गृह्णाति अत गृह्णाति ततः तं सर्पो भूत्वा दशति भवतीभ्यः कदाचित् अस्याः प्रत्यक्षीकृता विक्रिया अनेकशः कथमेव सम्पूर्णमपि मे मनोरथं नाभिनन्दामि। सर्वेभ्यः धन्यवादः। सर्वे छात्राः उत्तमम् अभिनयं कृतवन्तः। अधुना एते लघुबालिके अस्मान् आह्वयतः गच्छामः तत्र एकं बालगीतं सादरीकुर्वन्ति आर्या देशपाण्डे, दुर्गा देशपाण्डे च। नमो नमः नमो नमः मम नाम आर्या मम नाम दुर्गा एतत् अस्माकं क्रीडाक्षेत्रमस्ति आगच्छन्तु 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 क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति एक बिडालं म्याऊ म्याऊ क्षेत्रे अस्ति एक बिडालं म्याऊ म्याऊ अत्र म्याऊ म्याऊ तत्र म्याऊ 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 सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति एक शुनकः भो भो क्षेत्रे अस्ति एक शुनकः भो अत्र भो तत्र भो सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे अस्ति एका चटका चूचू चूचू क्षेत्रे अस्ति एका चटका चूचू अत्र चूचू तत्र चूचू चूचू सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु क्षेत्रे आर्यादुर्गयोः सख्याः अपि आगताः। स्पृहामोद्गी श्रियामोद्गी च चटकाः पश्यतः आनन्दिते भवतः। शृणुमः तयोः गीतं चटका चटका रे चटका। नमो नमः मम नाम श्रिया राहुल मोदगी नमो नमः मम नाम स्पृहा राहुल मोदगी आवां संस्कृतगीतं गायावः चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहगा चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहगा नीरेण वससि सुखेन डयसि खादसि फलानि मधुराणि नीरेण वससि सुखेन डयसि खादसि फलानि मधुराणि विहरसि विमले विपुले गगने नास्ति जनः खलु वारयिता वारयिता चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहगा चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहगा माता पिता राविह मम नस्त एकाकी खलु खिन्नोऽहम् माता पिता राविह मम नस्त एकाकी खलु खिन्नोऽहम् एहि समीपं चिव चिव मित्रं ददामि तुभ्यं बहुधान्यं चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहगा चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहगा चणकं स्वीकुरु पिबरे नीरं त्वं पुनरपि रट चिउ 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 चणकं स्वीकुरु पिबरे नीरं त्वं पुनरपि रट चिउ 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 तोषय मां कुरु मधुरालापं पाठय
तव भाषां चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहग चटका चटका रे चटका चिउ चिउ कूजसि त्वं विहग धन्यवादः। अत्र सर्वे संस्कृत अनुरागिणः खलु। शृण्वन्तु सर्वे, एषा लघुबालिका सर्वेषां कृते किं वदति। गीतमस्ति शूरावयं सादरकर्त्री स्पृहा मोदगी। नमो नमः। मम नाम स्पृहा राहुल मोदगी। अहं संस्कृतगीतं वदामि। शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। दृढमानसाः गतलालसाः प्रियसाहसाः सततं जनसेवकाः अतिभावुकाः शुभचिन्तकाः नियतं। शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। गतभीतयो धृतनीतयो दृढशब्दयो निखिलाः यामो वयं समराङ्गणं विजयात्रिनो बालाः। शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। जगदीश हे परमेश हे सकलेश हे भगवन् जयमङ्गलं परमोज्ज्वलं नो देहि परमात्मन्। शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां। धन्यवादः। धन्यवादाः स्पृहा। अधुना सर्वे संस्कृत विश्वं प्रवेशामः। चित्रप्रदर्शनीं पश्यामः। निर्मातारः सन्ति अष्टमी कक्षायाः छात्राः। अधुना नभा सादरीकरिष्यति विविधानि धातूनि। अधुना आदि सादरीकरिष्यति शरीरस्य विविधाः अङ्गाः। प्रहर्ष सादरीकरिष्यति तंत्रज्ञानम्। वैद्युतकं भ्रमणध्वनिः आकाशवाणी यन्त्रम् अंकसंगणकः अक्षरफलकं मुद्रकः संगणकः चित्रग्राहिणी ध्वनिक्षेपकः द्वारघण्टिका हस्तघटी शीतकपाटिका क्षालनयन्त्रं समीकरः पिञ्जः विद्युत्कोशः सांद्रमुद्रिका दण्डदीपः विप्रकृष्टः स्मृतिशलाका
सृष्टी सादरीकरिष्यति विविधाः उपजीविकाः। वैद्यः, आरक्षकः, अभियन्ता, सैनिकः, शिक्षकः, अधिवक्ता, वैज्ञानिकः, गायिका, नर्तकी, वार्तिकः, धनागारपतिः। धन्यवादः। श्रुति सादरीकरिष्यति विविधानि पात्राणि। कमण्डलुं, चमसः, छुरिका, दर्वी, घटः, हसन्ती, कसोरिका, ऋषिजं, शोधिनी, बेल्लनं, दीपः। अथर्वशिम्पी सादरीकरिष्यति कतिचन व्यपदेशः। जयति सादरीकरिष्यति विविधानि विभूषणानि। अंगुलीयकं, नासापुष्पं, कंकणं, ग्रैवेयकं, केयूरः, किङ्किणी, मुक्ता। सार्थक सादरीकरिष्यति विविधानि फलानि। आम्रं, द्राक्षं, कदली, सेवफलं, कलिंगं, मधुकर्कटी, नारंगं, पनसं, दाडिमं। धन्यवादाः। वेदान् सादरीकरिष्यति विविधानि वस्त्राणि। करान्थुकं, धौतवस्त्रं, उष्णीषं, युतकं, पुरुकं, गलपट्टः, कटिबन्धः, करवस्त्रं, पदकोशः,
कञ्चुकः शाटिका अर्धोरुकं निचोलः हस्तकोशः प्रोञ्छः टोपिका वृष्टियुतकम् अर्धनिचोलः सुनिधि सादरीकरिष्यति विविधानि विभूषणानि। केयूरः हारः किङ्किणी अङ्गुलीयकं मेखला कर्णपूरः कङ्कणं नासाभरणं नूपुरः मुक्तावली। धन्यवादाः। नीरज सादरीकरिष्यति विविधाः पशवः। भल्लूकः गवयः महिषः वृषभः मेध्यवानरः उद्धिलावः धेनुः मकरी मृगः गजः नभा सादरीकरिष्यति विविधानि शाकानि। रक्तफलं हरितं वृन्ताकं मरीचिं। धन्यवादाः। जयति सादरीकरिष्यति विविधाः वृक्षाः। तुलसी घृतकुमारी अडुलसा तैलपत्रम् अश्वगंधा निम्बः गिरिनिम्बः जपाकुसुमं पारिजातः बेलः। धन्यवाद सर्वेभ्यः छात्रेभ्यः भवन्तः परिश्रमान् दृष्ट्वा संस्कृतस्य भविष्यं प्रकाशमानः अस्ति इति विश्वासः प्राप्तः। अधुना पश्यामः प्राचीन तथा अर्वाचीन ज्ञानस्य अपूर्व संगमः। अस्माकं सम्भाषणवर्गस्य छात्रा तथा च तान्त्रिक सहाय्य प्रमुख आदि श्री कोरडे चित्ररूपेण कथा सादरीकरिष्यति। आदित्यः काचकलशः च। एकस्मिन् ग्रामे एकः बालकः तस्य मात्रा सह वसति स्म। बालकस्य नाम आदित्यः। आदित्यस्य पञ्चमे जन्मदिने तस्य माता तस्मै एकं काचकलशं दत्तवती। एतत् उपहारं सः बहु आनन्देन स्वीकृतवान्। सः उपहारार्थं मातरं धन्यवादः इति उक्तवान्। रात्रौ यदा आदित्यस्य माता निद्रितवती तदा सः जिह्वालौलेन चाकलेहैः परिपूर्णं काचकलशं पश्यति। आदित्यस्य कृते चाकलेहस्य स्वादस्य अपेक्षया अन्यत् मधुरमेव नासीत्। आदित्यः चाकलेहानि यथाक्षमं खादितुम् इष्टवान्। सः नियन्त्रणे न भवति हस्तं च काचकलशे स्थापयति स्म। सः प्रथमे प्रयासे एव मुष्टितमात्रान् चाकलेहैः पूरयितुम् इच्छति स्म। सः तथा एव कृतवान्। परन्तु एका समस्या आसीत्।
यदा सः हस्तं बहिः निष्कासयितुं प्रयत्नं करोति स्म तदा कानिचन चाकलेहानि हस्तात् अधः पतन्ति स्म यतः काचकलशस्य मुखं बहु लघु आसीत्। सः दृष्टवान् यत् एकवारे 3 चाकलेहानि एव सः बहिः आनयितुं शक्नोति स्म। आगामी दिने सः पुनः एकवारं बहूनि चाकलेहानि काचकलशात् आनयितुं प्रयत्नं कृतवान्, परन्तु सः असफलम् अभवत्। एतत् कृते यदा आदित्यः कृतवान् तदा सः किं पठितवान्? कश्चन महान् कार्यं वास् न भवति। बहु लघूनि पदानि रोहणेन वयं बृहत् कार्याणि कर्तुं शक्नुमः। धन्यवादाः। ओहो, अतीव रमणीया कथा एषा। एषा कथा आदिशा स्वयमेव लिखिता, संस्कृते अनुवादिता, चित्ररूपेण परिवर्तिता च। कल्पनायाः सीमा नास्ति खलु एव। धन्यवादाः आदिश्री। अधुना एषः लघुबालः तस्य माता समवेत एकं गीतं सादरीकरोति। सादरकर्तारौ सौ श्रद्धा कुलकर्णी शुक्ल, चिरंजीव सत्कर्ष शुक्ल। कृष्ण कृष्ण आमम्ब दुग्धं पीतं नवम्ब वदसि असत्यं न अम्ब मुखमुद्घाटय हा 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 हा। अत्र सर्वे बालकाः स्वप्रतिभां दर्शितवन्तः। प्रतिभावानः भारतः एव अत्र दृश्यते। अतः एतेषां कृते एकं गीतं समर्पयामि। गीतमस्ति लघुहृदयम् अस्ति इत्युक्ते दिल है छोटा सा। सादर करती भार्गवी कृष्णकांत देशपांडे। नमो नमः। मम नाम भार्गवी। अद्य अहं गीतगायनं करोमि। लघुहृदयमस्ति लक्ष्मीयमाशा उत्साही मनसः सरिलेयमाशा चन्द्रतारादि स्पृष्टुं हि आशा अम्बरेषु उद्येतुमाशा। लघुहृदयमस्ति लक्ष्मीयमाशा उत्साही मनसः सरिलेयमाशा चन्द्रतारादि स्पृष्टुं हि आशा अम्बरेषु उद्येतुमाशा। लघुहृदयमस्ति लक्ष्मीयमाशा। गन्धितास्यामहम् अद्यैवं तु पुष्पमुद्याने गन्धायते यथा वारिदानामहं प्रावृत्य उत्तरीयं विहरेयं वातुला भूत्वा स्वकेशशिखायां जगद्बन्द्या। लघुहृदयमस्ति लक्ष्मीयमाशा उत्साही मनसः सरिलेयमाशा।
स्वप्ना लघुहृदयमस्ति नग्वीर्य भाषा उत्साही मनसः चरिलेय भाषा चंद्रतारादि स्पृष्टुं हि आशा अंबरेषु उदयितुमाशा लघुहृदयमस्ति नग्वीर्य भाषा उत्साही मनसः चरिलेय भाषा. धन्यवाद. सत्यम अस्माकम् अपि एका लघ्वी आशा अस्ति. मुखे मुखे भवतु संस्कृतम्. अत्र अधुना अस्माकं सम्भाषणवर्गस्य ज्येष्ठतमछात्रः रमाकान्त काळे महोदयः एका विनोदकणिका सादरीकरिष्यति. नमो नमः. अधुना अहम् एका हास्यकणिका वदामि. हास्यकणिका इति कथयामि यतः अनन्तरं भवन्तः हसिष्यन्तु इति अपेक्षाम्. मम कणिकायाः शीर्षकम् आलसस्य शिखरः इति अस्ति. शृण्वन्तु. एकः मनुष्यः माम् उक्तवान्, महोदय, वृक्षस्य उपरि किं कारणेन आरूढवान्? अधः अवतरतु. अहम् उक्तवान्, किमर्थम् अहं न अवतरामि, यतः अहम् अतीव आलसी अस्मि. सः आश्चर्येण पुनः पृष्टवान्, भो महोदयः, यदि भवान् आलसी अस्ति तर्हि किमर्थं वृक्षे आरूढवान्? अहं तत् सम्यक् उत्तरं दत्तवान्. अहं वृक्षे न आरूढवान्. अहं तु अत्र भूम्यां निद्रामि स्म. तदा वृक्षनासम्. इदानीं न जानामि कोऽपि मनुष्यः अत्र बीजवपनं कृतवान्. धन्यवादः. धन्यवादाः काळे महोदयः. सम्भाषणवर्गस्य कश्चन छात्रः तेषां मनोगतं व्यक्तीकरिष्यन्ति. प्रथमम् अहं डॉक्टर मीनल गोडसे भगिनीम् आह्वयामि. सर्वांना माझ्या म्हणजे डॉक्टर मीनल गोडसे हिच्या संस्कृत दिनानिमित्त हार्दिक शुभेच्छा. या लॉकडाऊनच्या काळात माझी वर्गमैत्रीण डॉक्टर सौ सुप्रिया जोशी हिने जेव्हा गौरी महोदयांच्या क्लासबद्दल आमच्या ग्रुपवर टाकलं तेव्हा माझा आनंद गगनात मावेनासा झाला. कारण संस्कृत ही माझी आवडती भाषा आणि माझा संस्कृतचा परिचय फक्त शालेय जीवनापुरताच मर्यादित. त्यानंतर काळाच्या ओघात ती विस्मरणातच गेली जणू. मग अस्मादिकांनी ठरवलं की हा क्लास जॉईन करायचा, पण तरी देखील मन साशंक होतं. मग मी गौरीताईंना फोन केला. त्यांचा मधाळ आणि आश्वासक आवाज ऐकून मनाने उभारी घेतली आणि 21 ते 30 हा त्यांचा बेसिक कोर्स मी केला. त्यानंतर त्यांच्या शिकवण्याच्या हातोटीमुळे जी मनाला गोडी लागली तिने मी परत मागे वळून बघितलंच नाही. बेसिक नंतर मी त्यांचा ॲडव्हान्स जॉईन केला. आता मी त्यांचा संस्कृत ग्रामर पण करते आहे आणि स्तोत्र पठणाची त्यांची हातोटी तर काय विचारायलाच नको. आता काही आम्ही गौरीताईंची पाठ सोडणार नाही. त्यांच्याकडनं कायमच संस्कृत शिकतच राहणार. बघा, गौरी महोदयावरनं त्या आमच्या गौरीताई केव्हा झाल्या कळलंच नाहीत. आमच्या वर्गात खरं म्हणजे तर सगळेच आबालवृद्ध, अगदी बालगोपालांपासून ते वयस्कर लोकांपर्यंत सर्व शिक्षक. पण आमचं आता एक कुटुंब निर्माण झालंय आणि हा जिव्हाळा आणि आपुलकी गौरीताईंना आमच्याबद्दल आणि आम्हाला गौरीताईंबद्दल वाटते. ह्यातच गौरीताईंच्या सुगम संस्कृत या क्लासचं यश आहे. गुरुर्देवो भव. धन्यवादाः भगिनी. अत्र अधुना सौ संध्या मात्रे महोदया स्वनिवेदनं सादरीकरिष्यति. नमो नमः. अद्य श्रावणी पूर्णिमा दिनः अस्ति. सर्वान् रक्षाबन्धन पर्वस्य शुभाशया. अद्य संस्कृतदिनः अस्ति. संस्कृतं जगतः एकतमा अतिप्राचीनः समृद्धः शास्त्रीयस्य भाषा वर्तते. संस्कृतवाङ्मयं विश्ववाङ्मये अद्वितीयस्थानम् अलङ्करोति. संस्कृतस्य प्राचीनं ग्रन्थाः वेदाः सन्ति. संस्कृतात् एव अधिका भारतीयभाषा उद्भूता. संस्कृतभाषा अध्यात्मेन सह अनुबन्धति. संस्कृतभाषेत उच्चारणस्थानानां परिग्रहः अस्ति. ब्रह्माण्डस्य कणे कणेषु गतिः अस्ति. गतेः ध्वनिः
ध्वन्यः शब्द शब्दात् भाषा च इति संस्कृतभाषा कल्पयति। संस्कृतभाषायाः श्रियायाः पृष्ठतः ऋषीणां मुनीनां च परिश्रम सन्ति। श्वासे सन्निविष्टा एषा भाषा। एतस्य भाषायाः उच्चारैः सम्पूर्णं शरीरं कार्यान्वितं भवति। देववाणी, सूरवाणी, गिर्वाणवाणी, अमरभारती, सूरभारती इत्यादिभिः नामाभिः एषा भाषा प्रसिद्धा। राष्ट्रीयवाक्यं सत्यमेव जयते एतत् संस्कृतभाषायाम् अस्ति। तथा भारतीय आयुर्विमा महामण्डलस्य योगक्षेमवाहिन्याम् एतत् वाक्यम् अपि संस्कृतभाषायाम् अस्ति। संस्कृतेन संस्कृत्याः रक्षा भवति। अधुना जनाः संस्कृतभाषा विस्मरन्ति, परन्तु अद्यतनीय तन्त्रज्ञानयुगे संस्कृतभाषा अतीव प्रभावी भाषा अस्ति। एकस्य शब्दस्य नैके समानार्थकाः शब्दाः संस्कृतभाषायां भवन्ति। यथा गजं शताधिकाः शब्दाः सन्ति, सिंहम् 80 अधिकाः शब्दाः सन्ति, हास्यं 99 शब्दाः सन्ति। संस्कृतभाषा बुद्धया उच्चता वर्धयति। अधुना वयं संस्कृतभाषा प्रमोदेन पठामः। तस्य श्रेय गौरी महोदयां गच्छति। वयं सर्वे संस्कृतं पठितवन्तः, तर्हि अन्वयं न कर्तुं शक्नुमः। तदा वयं दुःखितवन्तः, परन्तु अधुना ऑनलाइन वर्गेण सर्वं शक्यं भवति। वयं सम्पूर्णतः संस्कृतसम्भाषणं कर्तुं न शक्नुमः, परन्तु गुरुवर्येः शनैः शनैः प्रयासः कृत्वा वयं संस्कृतसम्भाषणे उत्तमता प्राप्स्यामः इति आश्वासनं वयं भवतीं दद्मः। अतीव सुलभरीत्या संस्कृतसम्भाषणं गौरी महोदया पाठयति। सद्वर्तनं च विद्वत्ता तथा अध्यापनकौशल्यं शिष्यप्रियतमम् एतद्भि गुरोर्गुणौ चतुष्टयम्। गौरी महोदया कोटिशः प्रणामः, कोटिशः धन्यवादाः। धन्यवादाः भगिनी। अधुना सौ प्रमिला अमीन महोदया संस्कृतविषये स्वविचारं प्रकटीकरिष्यति। सर्वेषां कृते मम विनीतप्रणाम। संस्कृतभाषा अतिप्राचीनभाषा अस्ति। संस्कृतभाषा भारतस्य अस्मिता अस्ति। देवानां भाषा इति तस्याः ख्यातिः अस्ति। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः च संस्कृतभाषायाः भूषणानि एव। संस्कृतभाषायाः बहूनि सुभाषितानि सन्ति। संस्कृतभाषायाः अभ्यासेन वाणी निर्दोषा भवति। संस्कृतभाषा मम प्रियभाषा अस्ति। श्रावणपूर्णिमायां दिने विश्वसंस्कृतदिनम् अस्ति। अद्यतने ऑगस्ट मासस्य तृतीयदिनाङ्कः विश्वसंस्कृतदिनम् अस्ति। अखिले जगति जनाः एष दिनः विश्वसंस्कृतदिनम् इति समायोजन्ति। संस्कृतभाषायाः सर्वासां भाषाणां जननी अस्ति। संस्कृतभाषायाः इतिहासः 5,000 वर्षे पुरातनः अस्ति। संस्कृतसम्भाषणं कठिनं नास्ति। संस्कृतसम्भाषणं बहु सरलं। वयं प्रयत्नं कुर्मः। गौरी महोदया बहु सरलतया संस्कृतं पाठयति। तेन अस्माकम् आत्मविश्वासः वर्धते। अतः गौरी महोदयायै धन्यवादं व्याहरामि। अस्तु। धन्यवादाः भगिनी। अमरकोशः नाम संस्कृतशब्दानां बृहत् कोशः एव। एकस्य शब्दस्य कियतः पर्यायवाचिनः शब्दाः सन्ति? अमरकोशः संस्कृतस्य शब्दभाण्डारं खलु। तर्हि पश्यामः नाटिकाम् अमरकोशः। संस्कृतभाषा अतीव समृद्धा भाषा। एकस्य शब्दस्य भवन्ति नैके समानार्थकशब्दाः। क्वचित् एकस्य शब्दस्य विविधाः अर्थाः अपि भवन्ति। अध्येतॄणां सुखबोधाय समानार्थकशब्दानां पद्यमयीं रचनां कृत्वा पण्डित अमरसिंहेन अमरकोशः ग्रथितः। अमरकोशपठनेन कण्ठस्थीकरणेन च शब्दज्ञानं भवति। विविधशब्दानां वाक्यप्रयोगेण शब्दप्रभुत्वं सिद्ध्यति। यथेष्टं गृह्णन्तु शब्दरत्नानि अस्मात् शब्दरत्नाकरात्। अमरकोश प्रशंसा।
कवेरमरसिंहस्य कृतिरेषा सुनिर्मला आचन्द्रतारकं स्थेयात् नामलिङ्गानुशासनम्। आचार्ये का एषा भिन्ना विशालकपाटिका? अहो कियन्तः विविधः कोशः एतस्यां वर्तन्ते। आम्, सर्वेषां शास्त्राणाम् अध्ययनार्थम् एते कोशाः आवश्यकाः। कोशः नाम किम्? कोशः नाम संग्रह। यथा वयं वित्तकोशे धनस्य संग्रहणं कुर्मः तथैव भाषाकोशे शब्दानां संग्रहः भवति। कः तस्य उपयोगः? सुयोग्य प्रश्नः। संभाषणे लेखने च भाषाप्रभुत्व प्राप्त्यर्थ तथैव नैकेषां विषयाणां ज्ञानप्राप्त्यर्थं शब्दसम्पत्तेः संग्रहणम् अतीव आवश्यकम्। अस्माकं ग्रन्थालये संस्कृतिकोशः, चरित्रकोशः, विश्वकोशः, सुभाषितकोशः च इत्यादयः बहवः कोशाः वर्तन्ते। तेषु अमरकोशः नाम कश्चन विशेषकोशः। अमरकोशः इति नाम किमर्थं? किं विद्यते अस्मिन् कोशे? एषः संस्कृतशब्दानां संग्रह ग्रन्थः। अमरसिंह नाम पंडितः एतस्य रचयिता, अतः कोशस्य नाम अमरकोशः इति। पुरातनकाले यदा छात्राः अध्ययनार्थं गुरुकुलं प्रविशन्ति स्म तदा अध्ययनारम्भे ते अमरकोशं कण्ठस्थ कुर्वन्ति स्म। अधुना अपि तथैव प्रवर्तते। किं कोशः कण्ठस्थीकर्तुं शक्यः? तेन कः लाभः भवति? अथ किं पद्यमयः एषः ग्रन्थः ज्ञेयः। अतः श्लोकानां सुभाषितानां पठनम् इव तस्य कण्ठस्थीकरणम् अतीव सुलभम्। तत्र एकस्य शब्दस्य कृते नैके समानार्थकशब्दाः वर्तन्ते। क्वचित् एकस्य शब्दस्य नैके भिन्नाः अर्थाः अपि वर्तन्ते। अतः तस्य पठनेन अस्माकं शब्दसम्पत्तिः वृद्धिं गच्छति। अस्माकं स्मरणशक्तिः, धारणाशक्तिः च वर्धते। उच्चारणमपि शुद्धं भवति। वयमपि अमरकोश कण्ठस्य कुर्याम। तस्मिन् कति श्लोकाः सन्ति? उपसार्धसहस्र श्लोकाः सन्ति। तत्र 3 काण्डानि सन्ति। अतः त्रिकाण्डकोशः इति एतस्य अपरनामः। तथा नामलिङ्गानुशासनम् इति नाम्ना अपि विख्यात एषः कोशः। नामलिङ्गानुशासनम् इति शब्दस्य कः अर्थः? तदपि अस्य ग्रन्थस्य अपरं वैशिष्ट्यम्। अत्र न केवलं समानार्थकशब्दः अपि तु तेषां लिङ्गनिर्देशः कृतः। तेन भाषायाः आकलनं प्रयोगः सुकरः भवति। आचार्य, तेन वयं संस्कृतानि नाटकानि च विनायासं पठितुं शक्नुमः खलु? निश्चयेन। तर्हि इतः परः सर्वेः अमरकोशस्य पठनम् अवश्यं कर्तव्यमेव। अधुना एताः सर्वाः अमरकोशस्य कतिचन पङ्क्तयः गायन्ति। चितं तु चेतो हृदयं स्वान्तं हन्मानसं मनः लोहितो रोहितो रक्ता शोणाकोकानदाच्छविः सिंहो मृगेन्द्र पञ्चास्य हर्यक्ष केसरी हरिः विद्वान् विपच्छिदोषज्ञ संख्यावान् पंडिता सुधिः पत्रं पलाशं छदनं दलं पर्णाच्छदा पुमान् द्विरेफपुष्पलिङ्गभृङ्गा षट्पदा भ्रमरालयः ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती
सर्वज्ञ सुगतो बुद्धो धर्मराजस्तथा गतः दिशस्तु ककुभ काष्ठा आशाच्च हरितच्छतः नभोऽन्तरिक्षं गगनम् अनन्तं सुरवर्त्मखम् सत्वरं चपलं तूर्णम् अविलम्बितम् आशुचः मुत्प्रीतिः प्रमदो हर्षः प्रमोदामोदसम्मतः 3 शुक्लशुभ्र शुचिश्वेत विशदश्वेत पाण्डरः 3 अटव्यरण्यं विपिनं गहनं काननं वनम् 3 स्वर्णं सुवर्णं कनकं हिरण्यं हेमहाटकम् वृक्षो महीरुहः शाखी वितपी पादपस्तरुः महीग्रे शिखरिक्ष्मावृत् अहार्य धरपर्वतः अभ्रं मेघो वारिवाहः स्तनैर्नुर्बलाहकः आपः श्रीभूम्निवार्वाणि सलिलं कमलं जलम् बुद्धिर्मनीषाधिषणा धीः प्रज्ञाशेमुषी मतिः शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः उत्तमाङ्गं शिरशीर्षं मूर्धानामस्तको श्रियाम् सर्वेभ्यः धन्यवादः। सम्भाषणवर्गे विविधेषु ग्रामेषु राष्ट्रेषु छात्राः सम्मिलिताः आसन्। तैः छात्रैः एका प्रतिज्ञा कृता अस्ति। का अस्ति तेषां प्रतिज्ञा? शृणुमः एकं गीतं ग्रामे नगरे समस्तराष्ट्रे सादरीकुर्वन्ति सम्भाषणवर्गस्य ज्येष्ठाः छात्राः। ग्रामे नगरे समस्त राष्ट्रे रचेम संस्कृत भवनम् रचेम संस्कृत भवनम् ग्रामे नगरे समस्त राष्ट्रे रचेम संस्कृत भवनम् रचेम संस्कृत भवनम् इष्टिका विना वृत्तिका विना केवल संभाषण विधया संस्कृत संभाषण कलया ग्रामे नगरे समस्त राष्ट्रे रचेम संस्कृत भवनम् रचेम संस्कृत भवनम् शिशुबालानां स्मितमृदुवचने युवयुवतीनां मञ्जुभाषणे शिशुबालानां स्मितमृदुवचने युवयुवतीनां मञ्जुभाषणे वृद्धगुरूणां वत्सलहृदये वृद्धगुरूणां वत्सलहृदये रचेम संस्कृतभवनम् रचेम संस्कृतभवनम् ग्रामे नगरे समस्त राष्ट्रे रचेम संस्कृतभवनम् रचेम संस्कृतभवनम् अरुणोदयतः सुप्रभातं शुभरात्रिं निशि संवदेम अरुणोदयतः सुप्रभातं शुभरात्रिं निशि संवदेम निवानिशं संस्कृतवचनेन
दिवानिशं संस्कृतवचनेन रचेम संस्कृतभवनं ग्रामे नगरे समस्तराष्ट्रे रचेम संस्कृतभवनं वचनललितं श्रवणमधुरं वचनललितं श्रवणमधुरं रचयेम संस्कृतभवनं ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनं मूलशिला सम्भाषणमस्य हिन्दुजनैक्यं शिखरमुन्नतम् मूलशिला सम्भाषणमस्य हिन्दुजनैक्यं शिखरमुन्नतम् सोपानं श्रवणादिविधानं रचयेम संस्कृतभवनम् ग्रामे नगरे समस्तराष्ट्रे रचेम संस्कृतभवनं ग्रामे नगरे समस्तराष्ट्रे रचेम संस्कृतभवनम् इष्टिकाम्येन वृत्तिकाम्येन केवल सम्भाषण विदया संस्कृत सम्भाषण कलया ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनं सर्वेभ्यः जनेभ्यः बहवः धन्यवादः यत् भवन्तः संस्कृतछात्राणां प्रयासं दृष्टवन्तः। अहम् अधुना अग्रिमकार्यक्रमस्य सूत्रसञ्चालनार्थम् आह्वयामि। नमो नमः। मम नाम मीनाक्षी। अद्य बहु कठिनं दायित्वं मम उपरि दत्तमस्ति, इत्युक्ते आभारप्रदर्शनस्य दायित्वम्। अद्य आभाराणां भारः तु परकीयाणां भवति खलु। संस्कृतरसिकाणां तु एकः एव परिवारः भवति, तथापि रीति अनुसारम् अहम् एतत् कार्यं करोमि। अद्य अस्माकं प्रमुख अतिथिः प्राध्यापक डॉक्टर अनिरुद्ध मंडलीक महोदयः बहु उत्तमं मार्गदर्शनं कृतवन्तः। वयं बहु ऋणिनः स्मः महोदय। एवमेव भवतां स्वरमाधुर्येण संस्कृतज्ञानरसपानं कर्तुम् उत्सुकाः वयं सर्वे। अस्माकं छात्राणां परिवारजनाः ये अस्मान् सोढुं शक्तवन्तः, ये सर्वदा अस्मभ्यं साहाय्यं कृतवन्तः, तेषामपि वयं ऋणिनः। ये ज्येष्ठाः अस्माकं कार्यक्रमस्य कृते शुभेच्छाः दत्तवन्तः, तेषामपि वयं ऋणिनः। तथा च भवन्तः सर्वे श्रोतारः, ये विना कार्यक्रमः यशस्वी भवितुं न शक्नोति। भवद्भ्यः अपि अहं धन्यवादान् व्याहरामि। प्रसारमाध्यमेभ्यः अपि अहं धन्यवादान् व्याहरामि। तथैव सर्वेभ्यः ज्ञात अज्ञातेभ्यः सर्कारेभ्यः अहं सुगमसंस्कृतपरिवारतः पुनश्च धन्यवादान् व्याहरामि। धन्यवादाः। शुभदिनम्। अनेके धन्यवादाः। कियत् सुन्दराणि कम्पनानि वयं सर्वे अनुभवामः।
संस्कृतभाषायाः कम्पनं संस्कृतस्य उच्चाराणां सुन्दरलहरी। यदि माता संस्कृतेन वदति तर्हि बालकाः तस्याः अनुकरणं कुर्वन्ति, यतः संस्काराः कोऽपि न करोति। ते सद्गुणीजनान् दृष्ट्वा स्वयं प्रेरणया भवन्ति। अस्माकं गुरुवर्या गौरी जोशी एवमेव वदति, संस्कृतभाषा सेवाकार्यं पाठयति, सर्वान् समावेशयति इति। तस्याः वचनस्य वयं सर्वे अनुकरणं करिष्यामः। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयम्।